హరి ఓం దేవీ భాగవతంలోని మణిద్వీప వర్ణనం ఈ మణిద్వీప వర్ణనం అనేది దేవి భాగవతంలో దశమ అధ్యాయంలో ఉన్నది వ్యాస ఉవాచ బ్రహ్మలోకాదు సర్వలోకొస్ एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः पुरा कल्पितो मनस्वेच्छया सर्वादौ निजवा प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकस्मृतः नैतत्समं त्रिलोक्यान्तु सुन्दरं विद्यते क्वचित् क्षत्रिभूतं त्रिजगतो भव छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तमा बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोधधिः मरुत्सङ्गट्टनोत्कीर्णतरङ्गशितसङ्कुलः रत्नाच्छवालुकायुक् तो जष शङ्खसमाकुलः वीचिसङ्घर्ष सञ्जातलहरीकणशीतलः नानाध्वजसमायुक्तनापोतगतागतैः विराजमानः परितस्थिरत्नद्रुमो महान् तदुत्त उत्तरमयो धातु निर्मितो गगने ततः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः रक्षकानि वसन्ति मोदमाना समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृपां दर्शनार्थं समायान्ति ये देव जगदीषितुः तेषां गणावसं वा यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयहेशाखुराघातभदिरीकृतदिग्मुखः गणैः किल किल वेत्रहस्तैश्च ताडिताः देवका देवसङ्घानां भ्राजन्ते तत्र भूमिपा तस्मिन् कोलाहले राजन्नशब्दः केनचित् क्वचित् कस्यचिच्रूयतेऽत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविध राजन् न रत्नद्रुमविराजिताः तदुत्तरं महासारधातुनिर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि चिरः तेजसा स्याच्च तगुणः पूर्वशालादयम् परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वस्तास्तत्र सन्ति च निरन्तरं पुष्पयुधाः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोद्राः करिणिकाराश्च सिंसुपाः देवदारु काञ्चनारा आम्लाश्चैव सुमेरवः लिकुचाहिङ्गुलाश्चैलालवङ्गः कट्पलास्तदा पाटलामुचुकुन्दाश्च फलिन्यो जगने पलाः तालास्तमालाशालाश्च कङ्कोलनागभद्रकाः पुन्नागाः पीलवसाल्वका वै कर्पूरशाखिनः च दाडिमाः गणिका बन्धुदेवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुदेवाश्च तथा वै कनकद्रुमाः काला गुरुद्रुमाश्चैव तथा चन्दनपादपाः